वेतालकथा वचनभङ्गः मया एतावता बहवः उपायाः आश्रिताः, तथापि एषः धूर्तः वेतालः कथमपि माम् पराजितम् कुर्वन् एव अस्ति। एतस्य वशीकरणार्थम् कं वा उपायम् कुर्याम् इति चिन्तयन् दृढव्रतः त्रिविक्रमः पुनश्च वृक्षस्य समीपम् गत्वा वृक्षे स्थितम् शवम् स्कन्धे आरोप्य श्मशानाभिमुखं प्रस्थितवान्। तदा शवान्तर्गतः वेतालः अवदत्, हे राजन्, भवान् कस्मैचित् किञ्चित् वाग्दानं कृतवान् अस्ति इति मम भाति। तस्य वाग्दानस्य पूरणार्थम् एव कष्टानि सहमानः इव दृश्यते भवान्। यदा मया ऊहितं समीचीनं स्यात् तर्हि मम प्रश्नः यत् भवान् अन्तिमक्षणं यावत् वचनभङ्गं विना स्थातुं शक्नोति वा इति। इत्यन्तं प्राज्ञावन्तः सन्मार्गिणः मानवाः अपि कदाचित् स्थार्थप्रेरिताः सन्तः कृतं वाग्दानं स्वयं विस्मरन्ति। कीर्तिमती इति काचित् विद्यावती महाराज्ञी चन्द्रमुखी नामिकायै गन्धर्वकन्यायै कृतं वाग्दानं कथम् उल्लङ्घितवती इति निरूपयितुम् एकां कथां वदामि। तस्य श्रवणतः भवतः मार्गायासः अपि परिहृतः भवे। श्रद्धया शृणोतु तावत्। अनन्तरं वेतालः कथाम् आरब्धवान्। पूर्वं चन्द्रदेवः चोळदेशस्य राजा आसीत्। तस्य प्रतिवेशिराज्यस्य राजकुमारी कीर्तिमती। सा चन्द्रदेवस्य मातुः दूरबन्धुः एव। यदा कीर्तिमती बालिका आसीत् तदा एव चन्द्रदेवस्य माता कीर्तिमतीं स्नुषात्वेन स्वीकरिष्यामि इति कीर्तिमत्याः पित्रे वाग्दानं कृतवती आसीत्। तदारभ्य कीर्तिमती तत्रैव आसीत्। चन्द्रदेवस्य माता ताम् अत्यन्तं प्रीत्या पालयन्ती आसीत्। एवं बाल्यादारभ्य सहैव वर्धितवन्तौ इति कारणतः यथा यथा तौ प्रवृद्धौ तथा तथा कीर्तिमती चन्द्रदेवयोः मध्ये स्नेहः अपि प्रवृद्धः। यदा गृहे तयोः विवाहविषये चिन्तनम् आरब्धम् तदा कीर्तिमती किञ्चिद्दिव खिन्ना, यतः तयोः रूपे स्पष्टः भेदः आसीत्। चन्द्रदेवस्य रूपं सुन्दरं मोहकं च आसीत्, किन्तु कीर्तिमती न अपूर्वरूपवती। स्फुरद्वीपी चन्द्रदेवः कीर्तिमतीं परिणयति इति ज्ञात्वा कीर्तिमत्याः सख्यः मातुः वाग्दानस्य पूरणार्थं चन्द्रदेवः इदानीं कीर्तिमतीं परिणेयत्, किन्तु अग्रे काञ्चित् गन्धर्वकन्याम् एव परिणेयेत् सः इति रहसि परस्परं वार्तालापं कृतवत्यः आसन्। तदा तदा एतादृशं सम्भाषणं कीर्तिमत्याः कर्णपथम् अपि आगच्छति स्म। एतस्मात् नितरां खिन्ना सा कदाचित् चन्द्रदेवम् उद्दिश्य, अहं भवतः अनुरूपावधू नास्मि, अतः भवान् अनुरूपां काञ्चित् सौन्दर्यवतीं परिणयतु इति प्रार्थितवती। तदा चन्द्रदेवः मन्दहासपूर्वकं, कीर्तिमती, विवेकरहिताः केचन मूर्खाः आवयोः विषये असम्बन्धं प्रपलन्ति, तद्भवति श्रुतवती इति भाति। कालः एव यथा योग्यं निर्णयं करिष्यति इति उक्तवान्। चन्द्रदेवस्य एतैः निष्कल्मषवचनैः कीर्तिमत्याः सङ्कोचः अपगतः। अग्रे सा चन्द्रदेवं परिणीय सन्तोषेण आसीत्। वर्षाणि अतीतानि, किन्तु कीर्तिमत्याः अपत्यं न अभवत्। अतः कीर्तिमती मनसि एव खेदम् अनुभवन्ती आसीत्। अथ कदाचित् सौन्दर्यां पूर्णिमायां रात्रौ चन्द्रदेवः कीर्तिमत्या सह नदीतीरे विहरन् आसीत्। तस्मिन् एव क्षणे आकाशमार्गेण गच्छन्ती चन्द्रमुखी नामिका काचित् गन्धर्वकन्या तौ दृष्टवती। चन्द्रमुखी गन्धर्वराजस्य विद्युन्मयस्य पुत्री, परमसुन्दरी इति ख्यातिं प्राप्तवती आसीत् सा। गन्धर्वेषु कोऽपि सुन्दरः नास्ति इति तस्याः मनसि असमाधानम् आसीत्। चन्द्रदेवस्य सौन्दर्येण आकृष्टा अभवत् चन्द्रमुखी। तत्क्षणे एव अदृश्यरूपेण तौ अनुसृतवती सा। सन्तानं नास्ति इति दुःखेन स्तः तौ इति अपि सा ज्ञातवती।
तदा मौनम ततः निर्गता चंद्रमुखी पुनः कदाचित् एकाकितय वृंदावने विहरन्तः चंद्रदेवस्य पुरतः प्रत्यक्षी भूय स्वस्य विषये विवरणं वदन्ती मां वृणोतु इति प्रार्थितवती। अनूह्याम् एताम् घटनाम् दृष्ट्वा चकितः चंद्रदेवः विनयपूर्वकम् चंद्रमुख्याः अपेक्षाम् निराकृतवान्। तथापि चंद्रमुखी निरुत्साहम् नाप्राप्तवती। एकांते कदाचित् सा कीर्तिमत्या मिलित्वा चंद्रदेवेन कृतं निराकरणं विवृत्य चंद्रदेवः भवत्याः अतिशयेन अनुरागवान् अस्ति, अतः एव तस्य अनुरूपं सौन्दर्यवतीं माम् अपि तिरस्कृतवान् अस्ति सः। मया तु स्वयं प्रार्थना कृता आसीत्। भवतीं सर्वस्वं मन्यते चंद्रदेवः, सौन्दर्यस्य विषयः दूरे तिष्ठतु नाम, किन्तु भवत्याः अनपत्यतायाः कारणतः सः अपि महान्तं खेदम् अनुभवन् अस्ति। किम् एतत् उचितम्? भवती एव चिन्तयतु इति उक्तवती। चन्द्रमुख्याः वचनैः जातं खेदम् अप्रकटयन्ती कीर्तिमती। भवतु, अत्र भवत्याः आगमनस्य उद्देशः कः इति एतावता अपि न अवगतं मया इति उक्तवती। तदा चन्द्रमुखी, सर्वं विवृणोमि, शृणोतु तावत्। यदि भवती पत्युः आनन्दम् अपेक्षमाणा निःस्वार्थिनी पत्नी अस्ति, तर्हि चन्द्रदेवस्य अङ्गीकारं प्राप्य तेन सह मम विवाहं निर्णयतु। वर्षाभ्यन्तरे जनिष्यमाणेन पुत्रेण सह क्रीडिष्यन् आनन्देन कालं यापयेत् सः। अपत्यप्राप्त्या भवती अपि सन्तोषं प्राप्नुयात् एव। मम परिणयात् अपि भवती न विस्मरिष्यति सः। प्रत्युत भवत्याः निःस्वार्थबुद्धिं ज्ञात्वा भवत्याः विषये अधिकं गौरवं प्राप्य श्लाघमानः स्थास्यति। अतः सम्यक् चिन्तयतु इति उक्तवती। कीर्तिमती बहुकालं यावत् मौनं चिन्तयन्ती आसीत्। अन्ते चन्द्रमुखीन् उद्दिश्य, किन्तु मम एकः नियमः अस्ति इति उक्तवती। किं तत् इति आश्चर्येण पृष्टवती चन्द्रमुखी। अद्य चैत्रकृष्णपञ्चमी, अद्य आरभ्य एकं वर्षं यावत् समयावकाशं ददातु। तावती काले अपि अहं मातृत्वं न प्राप्स्यामि चेत् चन्द्रदेवः भवतीम् एव यथा वृणुयात् तथा प्रयत्नं करिष्यामि इति वाग्दानं कृतवती कीर्तिमती। अस्तु, तथैव भवतु इति उक्त्वा ततः निर्गतवती चन्द्रमुखी। कदाचित् देवदर्शनं कृत्वा मन्दिरतः प्रत्यागच्छन्ती आसीत् कीर्तिमती। मन्दिरस्य कस्मिंश्चित् कोणे कश्चन वृद्धः सन्यासी उपविष्टवान् आसीत्। सः कीर्तिमतीं हस्तसंज्ञया स्वसमीपम् आहूतवान्। कीर्तिमती सन्यासिनः समीपं गत्वा श्रद्धया तं नमस्कृतवती। सन्यासी हसन् आशीर्वादं कृत्वा, सन्तानः नास्ति इति निरन्तरं महत् दुःखम् अनुभवन्ती अस्ति वा अम्बा इति पृष्टवान्। कीर्तिमती अङ्गीकारपूर्वकं शिरः चालितवती। कृपया भवत्याः हस्तं प्रदर्शयतु तावत् इति उक्त्वा कीर्तिमत्याः वामहस्तं परिशीलितवान् सन्यासी। हस्ते विद्यमानाः रेखाः परिशील्य सः खेदमिश्रितेन स्वरेण, भवत्याः हस्ते सन्तानप्राप्त्यर्थं रेखाः एव न सन्ति इति उक्तवान्। पुनः क्षणं यावत् आलोच्य सः, किन्तु सन्तानः नास्ति चेदपि उज्ज्वलभविष्यतः चिह्नानि स्फुटं दृश्यन्ते, अतः एकं कार्यं कर्तुं शक्नोति वा भवती इति पृष्टवान्। वदतु स्वामिन् इति आनन्देन उक्तवती कीर्तिमती। एतस्य राज्यस्य उत्तरदिशि विन्ध्यपर्वतावली अस्ति इति भवत्या ज्ञातम् एव अस्ति। पर्वतानां मध्यभागे एकं खातम् अस्ति,
तेन मार्गेण अपरं तीरं प्राप्नोति चेत् वैकुण्ठेश्वर महर्षेः आश्रमः अस्ति। भवती पत्या सह चैत्रमासस्य शुक्लपक्षस्य प्रथमायां तिथौ सूर्योदयात् पूर्वं तत्र उपस्थिता भवतु। शरदृषेः कथनानुसारम् आवाम् अत्र आगतवन्तौ स्वः इति भवती वैकुण्ठेश्वरमहर्षिं वदतु। अग्रे किं करणीयम् इति सः एव विस्तरेण भवतीं सूचयिष्यति इति उक्तवान्। सन्यासिनः वचनैः पुनश्च चैतन्यं प्राप्य कीर्तिमती तथैव भवतु स्वामिन्, निश्चयेन तत्र गमिष्यावः इति उक्त्वा सन्यासिनं नमस्कृत्य ततः राजगृहं प्रत्यागतवती। तस्मिन् दिने रात्रौ पत्युः समीपे उपविश्य सर्वमपि विस्तरेण विवृत्य आवयोः भागस्य परीक्षणार्थम् एषः एकः एव अवसरः अवशिष्टः अस्ति। तस्मिन् सन्यासिनि मम प्रबलः विश्वासः अस्ति अपि, अतः कृपया भवान् अपि मया सह किञ्चित् परिश्रमं यदि कुर्यात् इति उक्त्वा मौनम् आश्रितवती। पत्न्याः उद्वेगं ज्ञात्वा चन्द्रदेवः, भद्रे, पतिपत्न्योः आवां सुखेन सह दुःखं सौख्येन सह श्रमं च विभज्य स्वीकुर्वः चेत् एव जीवनं सुखमयं भवति। अपेक्षा केवलं भवत्याः न, अपि तु आवयोः, अतः द्वौ अपि गमिष्यावः, कष्टं भवतु नाम इति उक्तवान्। सन्यासिनः वचनानुसारं कीर्तिमती चन्द्रदेवौ प्रस्थाय चैत्रमासस्य शुक्लपक्षस्य प्रथमायां तिथौ सूर्योदयात् पूर्वमेव वैकुण्ठेश्वराश्रमं प्राप्तवन्तौ। वृद्धः करुणामयः सः ऋषिः तौ आदरपूर्वकं स्वागीकृत्य आहारपानीयादिदानेन तौ सत्कृत्य कुशलप्रश्नान् पृष्टवान्। तदा चन्द्रदेवः मन्दिरे स्थितेन सन्यासिना उक्तं सर्वं निवेद्य सन्तानापेक्षां प्रकटितवान्। सर्वं श्रद्धया श्रुत्वा वैकुण्ठेश्वरः, चन्द्रदेवमहाराज, कृपया भवतः दक्षिणहस्तं दर्शयतु इति उक्तवान्। किञ्चित् कालं हस्तं परिशील्य सः ऋषिः, भवतः हस्ते अपि सन्तानरेखाः न सन्ति राजन्, किन्तु शरदृषेः कथनानुसारं चमत्कारः कोऽपि भवेत् एव इति उक्तवान्। चमत्कारः वा, तत् कथम् इति आश्चर्येण पृष्टवान् चन्द्रदेवः। तदा वैकुण्ठेश्वरमहर्षिः, आम्, चमत्कारः एव, कथम् इति विवृणोमि। इतः त्रियोजनपरिमिते दूरे अतिप्राचीनः कश्चन शिवालयः अस्ति। तत्रैव कश्चन प्राचीनः आम्रवृक्षः अपि अस्ति। सः वृक्षः वर्षे सकृत् एकं फलं ददाति। अपेक्षावान् यः कोऽपि आत्मशुद्ध्या प्रार्थयन् यदि वृक्षस्य अधः तिष्ठति तर्हि सः तत् फलं प्राप्नोति, किन्तु अपेक्षा न्यायपरा एव भवेत्, नो चेत् तत् फलं भूमौ पतति। अधः पतितं फलं खादति चेत् अपि प्रयोजनं नास्ति, तत् अञ्जलौ पतति चेत् एव अपेक्षा पूर्णा भवति। रात्रौ चन्द्रोदनसमये तत्र गत्वा स्वभाग्यस्य परीक्षां कुरुताम् इति विवृतवान्। महर्षेः वचनं श्रुत्वा कीर्तिमती त्वरया, अहम् अन्यत् किमपि न इच्छामि स्वामिन्, विवाहितस्त्रिया सत्या मया सन्तानापेक्षाकारणं न्यायपरं न वा इति पृष्टवती। महर्षिः तस्याः वचनं श्रुत्वा मन्दहासपूर्वकम्, अम्बा, अहं किम् उत्तरं ददामि, धर्मशास्त्रस्य विचारः अत्यन्तं सूक्ष्मः, तस्य गभीरतां देवः एव जानाति इति उक्तवान्। अनन्तरं महर्षेः वचनानुसारं कीर्तिमती चन्द्रदेवौ प्रयाणं कृत्वा चन्द्रोदयात् पूर्वं शिवालयं प्राप्तवन्तौ। वृक्षे सुवर्णकान्त्या प्रकाशमानं फलं दृष्ट्वा कीर्तिमती श्रद्धापूर्वकं वृक्षं नमस्कृत्य वृक्षस्य अधः अञ्जलिं प्रसार्य स्थितवती।
आश्चर्यं नाम चंद्रदेवः अपि अञ्जलिं प्रसार्य ततः किञ्चित् दूरे स्थितवान् आसीत्। चन्द्रोदयः अभवत्। वृक्षे विद्यमानं फलम् अधः अवतरत् साक्षात् चन्द्रदेवस्य अञ्जल्यां पतितम्। अनिरीक्षिताम् एतां घटनां दृष्ट्वा चकिता कीर्तिमती क्षणं यावत् विचिन्त्य चन्द्रदेवेन दत्तं फलस्य अर्धभागं सहर्षं स्वीकृतवती। ततः द्वाभ्याम् अपि तत्फलं खादितम्। तावत्पर्यन्तं मौनं स्थितवती कीर्तिमती, प्रभो भवतः अपेक्षा का इति ज्ञातुं शक्नोमि वा इति पृष्टवती। तदा चन्द्रदेवः किञ्चिद्दिवगाम्भीर्येण, कीर्तिमती, विद्यावती विवेकिनी च भवती मम वचनानि अवगन्तुं शक्नोति इति विश्वसिनि। एतस्य पवित्रस्य वृक्षस्य समीपे क्रियमाणा प्रार्थना न्यायपरा स्यात् इति यत् महर्षिणा उक्तं तत् स्मरति खलु भवती? सन्तानं नास्ति इत्येषः विषयः अस्माकं जीवने लोपरूपेण स्यात्, किन्तु एषः विषयः प्रकृत्या दृष्ट्या वैपरीत्यं वा अधर्मः वा न। प्रकृतिनियमाः न उल्लङ्घनीयाः इत्यत्र गौरवं प्रदर्शयन्तः वयं विधिलिखिते परिवर्तनम् अपेक्षामहे चेत् किं तत् उचितं भवेत्? तादृशी अपेक्षा पूर्णा भवेत् वा? एवं सन्देहं प्राप्तवान् अस्मि। दरिद्रः कश्चित् चौर्यं कृत्वा धनं सम्पादयति। अग्निसाक्षिपूर्वकं काञ्चित् परिणीय तां तिरस्कृत्य अन्यां परिणयति। एवं चेत् तस्य व्यवहारः धर्मविरुद्धः न भवेत् वा? एवं मम मनसि विविधाः सन्देहाः सन्ति। अतः एव किमपि निर्णेतुम् अशक्नुवन् अहं पवित्रवृक्षम् उद्दिश्य, हे धर्मदेव, अग्निसाक्षितया परिणीतवन्तौ आवां यावज्जीवम् आनन्देन जीवनं यथा कुर्याव तथा आशीर्वादं करोतु इति प्रार्थितवान् इति उक्तवान्। पत्युः वचनं श्रुत्वा निङ्ढूढा कीर्तिमती, सन्तानं नास्ति चेदपि चिन्ता नास्ति, गुणवान् पतिः तु अस्ति इति हृष्टा। ततः प्रस्थाय अनन्तरदिने सौ राजधानीं प्रत्यागतवन्तौ। केषञ्चिद्दिनानाम् अनन्तरं चैत्रकृष्णपञ्चम्यां तिथौ चन्द्रमुखी आगत्य कीर्तिमत्या मिलितवती। तदा कीर्तिमती ताम् आदरेण स्वागतीकृत्य सत्कृतवती। अनन्तरं चन्द्रमुखी, वाग्दानम् उल्लङ्घयन्ती मां क्षाम्यतु कृपया, मम पतिः एकपत्नीव्रतस्थः इति उक्तवती। प्रवृत्तं सर्वं निवेदितवती च। सर्वं श्रुत्वा चन्द्रमुखी, कीर्तिमती भाग्यशालिनी भवती, शीघ्रमेव पुत्रवती भविष्यति इति उक्त्वा ततः निर्गतवती। वैचित्र्यं नाम गच्छता कालेन कीर्तिमती सुन्दरस्य शिशोः कृते जन्म दत्तवती। वेतालः एवं कथां समाप्य अवदत्, राजन्, कीर्तिमती स्ववाग्दानम् उल्लङ्घितवती इति कारणात् स्वार्थपरा जाता, तथापि सन्तानभाग्यमेव तस्याः न आसीत्। तादृशी सा पुत्रवती अभवत्। किम् एतत् विचित्रं न? एतस्य सन्देहस्य समाधानं जानन् अपि यदि न वदेत् तर्हि भवतः शिरः सहस्रधा भग्नं भवेत् इति। तदा मौनं स्थातुम् अशक्तः त्रिविक्रमः, कीर्तिमती स्वार्थप्रेरिता वाग्दानं न उल्लङ्घितवती, मम सन्तानभाग्यं नास्ति इति भावनायाः उत्पत्तेः पूर्वम् एव चन्द्रदेवः धर्मसूक्ष्मम् उक्त्वा तस्याः सन्देहं निवारितवान् आसीत्। तया वाग्दानम् अनुसृतं चेत् चन्द्रदेवस्य कथानुगुणं धर्मः उल्लङ्घितः इति भवति। चन्द्रदेवस्य प्रार्थनायाम् अपि द्वन्द्वार्थः अस्ति। एकः अर्थः विधिलिखितं परिवर्त्य सन्तानदानेन एव अनुगृह्य आनन्देन जीवनं यापयितुम् अवसरं कल्पयतु इति। अपरः अर्थः सन्तानभाग्यं नास्ति चेदपि आनन्देन जीवितुम् आशीर्वादं करोतु इति। एतस्यां प्रार्थनायां विद्यमानः गूढार्थः अनुपमः एव। अतः
तयोः विधिलिखितं परिवर्तितं अभवत्। सुन्दरं शिशुं दृष्ट्वा तौ सन्तोषम् अनुभूतवन्तौ। धर्माधर्मयोः विषये सूक्ष्मज्ञानम् आसीत् इति कारणतः एव चन्द्रदेवस्य प्रार्थनातः असाध्यम् अपि सिद्धम् अभवत् इति उक्तवान्। एवं वदता राज्ञा यदा मौनभङ्गं कृतः तदा शवान्तर्गतः वेतालः ततः अदृश्य भूत्वा पुनश्च वृक्षे लम्बमानः स्थितवान्। समाप्त।